श्री गणेशाय नमः श्री राजराजेश्वर स्वामिने नमः श्री विष्णुवे नमः श्रुति स्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत् पाद शंकरम् लोकशंकरम् श्रीमद् भारत देशे तेलंगाना राष्ट्रे सुप्रसिद्ध श्री पार्वती राजराजेश्वर स्वामी महाक्षेत्रे दक्षिणकास्यां वेमलवाड़ पत्तने राष्ट्र प्रभुत्व संकल्पिते दिव्य क्षेत्र पुनरुद्धरण महाकार्ये भक्तजन प्रार्थनां कृपया अंगीकृत्य धर्म विजय यात्रांच पुरस्कृत्य समागतानां श्रृंगेरी जगतगुरु श्री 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 भारती तीर्थ महास्वामी करकम जगत गुरु श्री श्री श्री, श्री विधुशेखर भारती भक्ति महास्वा चरणसनिधुस्सर साणम्य समर्प्य स्वागताक्षरपुष्पाजलि राजर भीमेशोभित नगरे सोम केदारे श्रीपद्मनाभलसितं क्षेत्रं वरदं वन्दे विधुशेखरतत्त्वज्ञ शृङ्गेरीपीठशोभितभारतीयमहाभाग वन्दे त्वत्पादपङ्कजम् तीर्थ भूपते विदुषे खर वेद स्वागतम हे दयानिधे धर्मश्री प्रवर्तक यतीश्वर जय हे दर्शनाचार्य स्वागतम विधुषेखर श्रीगुण्टूरुमहाक्षेत्रभव्यानन्तवरे पुरे जाताय नागपञ्चम्यां नमस्ते विधुशेखर श्रीशृङ्गेरीमहास्वामि पारं पर्यक्रमोदित सप्तत्रिंशन्महाचार्य नमस्ते विधुशेखर जिज्ञासु शिष्यजनचातकवारिदाय प्रज्ञानपूर्णधिषणाय कृपान्विताय प्राज्ञाय पुण्यचरिताय सुबोधकाय तुभ्यं नमोऽस्तु गुरवे विधुशेखराय श्रीसंस्कृतान्ध्रतमिलान्वितकन्नडाद्य हिन्दी प्रधान श्रीभारतीय जनसंस्कृतिविज्ञ वन्दे त्वां श्रीजगद्गुरुवरम् विदुषेखरार्यम् आसेतु शीतनग भारतदेशवासि मान्यास्तिकोत्तम जनावळिपूजिताय पूज्यादिशङ्कर गुरोत्तमपूजकाय तुभ्यम् नमोऽस्तु गुरवे विधुशेखराय सद्विद्यया भुविजनं विमलं विधातुं श्रीवेदशास्त्रनि चयान्वितबोधसंस्थाः संवर्ध्य शिष्यनिकरं निपुणं विधत्से रचयिता भवद्विधेयः तिगुळ्ळश्रीहरिशर्मा पूर्वप्राचार्यः श्रीराजराजेश्वरसंस्कृतकलाशाला वेमुलवाड इत्थं भवत्पादसेवापरायणाः वेमुलवाडब्राह्मणाः श्रीराजराजेश्वरब्राह्मणनित्यान्नसत्रम् vem me la var